यशवंतराजे प्रतिष्ठान सविनय प्रस्तुयते मनुष्य देवो भव। लेखन कीर्ती कुलकर्णी, दिग्दर्शन नेपथ्य प्रकाश योजन यतीन माचेरे। मनुष्य देवो मातृके देहीच गोलिका पश्य मयैव भूरि काष्ठानि आनीतानि उद्मान समीपम्। एवं वा गणयामि। परमः वदामि नु मयैव भूरि काष्ठानि आनीतानि इति। त्वया गणितानि किं काष्ठानि? आम्। अपि जानासि वा परिगणनम्? अथ किम्? तर्हि वद तावत् कति एतानि? अपि ज्ञातं न शक्यं त्वया गणनम्। अरे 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 विरम्यतां तावत् अपि श्रुतं मास्तु कलहः। न विरम्यते किम्? अस्तु तर्हि अहमेव खादामि गोलिकां। न न मातृके विरमितं। पश्य आवयोर्न कोऽपि कलहः न वा विवादः। ए मनो न एवं किमपि कुरु। मातृके त्वमेव कथय केन भूरि काष्ठानि आनीतानि इति? अधिकतमानि काष्ठानि तु मनुबालया एव आनीतानि। विश्राम्यताम् अधुना। भो गच्छामि अहम्। अरे तिष्ठतु तावत्। अम्ब जलं च दीयतां कषायमपि। न न न खलु आवश्यकता। गच्छामि अहम्। किमपि साहाय्यम् अपेक्षते चेत् ज्ञापयतु माम्। दिगो आगच्छ रे अत्र। रुग्णालये युष्मान् बहु स्मराम्यहम्। अपि युष्माभिः स्मृतं न वा? आम्। अयि कमले अपि जानासि त्वम् एकवारं यदा अहं रुग्णालयात् गृहम् गच्छामः तदा दिगुना एव कषायः कृतः मह्यमपि दत्तः। अपि सत्यं न दिगो? आम्। अस्माकम् इदानीं दिगु प्रगल्भः खलु। मम अनारोग्यात् वयोधिक इव जातः। मा वदेव एहि वत्स दिगो एहि। इदानीं दुग्धं पिब। अम्ब मास्तु मह्यं दुग्धं न इच्छामि खलु। अयि कथमेवं वर्तसे? किंचित् तु पिब। दुग्धं पीत्वा ऊर्जा भवेत् तव। अम्ब
सत्यम न इच्छामि जिह्वा रुचिरेव नास्ति। मातृके देहि मह्यम् अहं पायामि। गृहान् कमले इदानीं तु पेयमेव। रमाकांत, किं सञ्जातम्? रुग्णालयात रक्तपरीक्षणं कृतं। तेन सिद्धं यत् शस्त्रक्रिया आवश्यकी एव, न कोऽपि अन्यमार्गः। किं? हे भगवान्, तर्हि का गतिः? शस्त्रक्रियार्थं बहुधनम् आवश्यकम्। अद्यवत रुग्णालये अपि भूरि व्ययः सञ्जातः। गृहम् आगत्य चिन्तयम् अग्रे कथं करणीयम् इति विचारेण सा गृहमानीता मया। तत्तु युक्तमेव। किं कथं करणीयं तर्हि? त्वया किं चिन्तयते? वैद्येन द्वित्राः सन्दर्भः दत्तः। महानगरे वर्तमान सेवासंस्थानां एन्जॉय इत्येषां पश्यमस्तावत् ततः किमपि सायं लभते न वा? अस्माकं परिश्येपि न कोऽपि अर्थसायं कर्तुं समर्थः लक्ष्यते। अतः सत्वरं महानगरं गन्तव्यमिति चिन्तयते मया। तत्र सुधीरस्य गृहे निविचामि कञ्चित् कालम्। परं सा निरोगा स्वस्था तु भवेत् नु। अम्ब, सा ध्रुवं स्वस्था भवेत्। त्वं चिन्तां मा कुरु। यत् किमपि करो, तया सत्वरं निरोगं भवितव्यमेव। अपि पीतं सर्वं दुग्धं? न सर्वं पीतं, किञ्चित् अवशिष्टम्। अस्तु, कालेन पिबत पुनः। पात्रं देहि मह्यम्। दिगो, एहि मनु अपि आह्वय। तिष्ठ, अहं प्रेषयामि ताम्। दिगो, अहम् अद्यैव महानगरं गच्छामि। अम्बा अस्वस्था नु, तस्याः शस्त्रक्रिया आवश्यकी। मनु, अहं कतिपयदिनानि महानगरं गच्छामि। अम्बया भोजनं प्रति त्वमेक्षसे, अवगतम्? वत्सो, मातृकां सायं दीयताम्। आम्। कमले, आमन्त्रयम्, अवधारय। न मा उत्तिष्ठ, सत्वरं प्रत्यागच्छामि। दिगो, अत्र गच्छ। किं तात? एतत् जालं परिमार्जय किल। आम्।
कथं भाति अधुना? श्वासपीडा जायते मध्ये कदाचित्, शीर्षवेदनापि बहु वर्तते। एवं वा? अस्माकं कृते एतस्य दर्शनापि असह्यं। स तु तत् सर्वं सहमानास्ति। कथं सहते सा एव जानाति। अथ किं? मातृभे, मा चिन्तां करोतु। निश्चितं स्वस्था भवेत् सा। निश्चितम्, ईश्वरः पश्यति सर्वं, तस्मिन् विश्वसिहि। अनया न कदापि कस्यापि दुश्चिन्तितं। सर्वेषां यथाशक्ति सहायमेव वितीर्णं तया। अतः तस्यापि सर्वं कुशलमेव भवेत्। स तु पश्यति एव सर्वं। तत् सत्यम्, ईश्वरेण सर्वं दत्तं खलु। परमेश व्याधिरपि दत्तः, तेन मम परिवारः दुःखे न्यस्तः। शस्त्रक्रियार्थम् एतावत् धनमपि कुतः प्राप्तव्यम्? मधेतुना सः ऋणभागी भवेत्, एतन्न कदापि अनुमन्यः। एतावती बाल्ये दिगुमनु अपि गृहकर्मणि कष्टाश्रितौ। मातुः वृद्धावस्थायां मया खलु तस्याः सेवा करणीया। परमिदानीं तु तस्यामेव मम सेवाभारः आपतितः। पश्य कमले, एवं किमपि अधुना मा चिन्ताय। तेषां कृते एव त्वया सत्वरं निरोगं कुशलं भवितव्यं। तं देवं श्रद्धेहि। चलतु इदानीं विश्राम्यताम् अधुना। भ्रातृजये, यत् किमपि करणीयं, किमपि भोज्यं वा चेत् निसङ्कोचं वदतु। चलतु इदानीं। अयि मनो, आगच्छसि अस्मद्गृहं बालैः सह क्रीडनार्थम्? अस्तु अस्तु। कमले, अनुष्णं सूपं भवेत्, पिबतावत्। अम्ब न इच्छामि खलु, अस्वस्थं जायते। अपि दृष्टं मनो, कथं करोति एषा? न किमपि अनुमन्यते। पिब, अन्यथा तर्जयामि। भवती तु मनोरपि कनिष्ठा इव वर्तते। अथ किम्? अहं पितामही अपि ज्येष्ठा। अहं पालयामि चेत् सर्वस्य प्राशनाम् आवश्यकम्। अपि अवगतम्? आर्ये, मास्तु एव, विरमत्वम्। पिब तर्हि। दिगो, जलमाने। अम्ब, पश्य। किं मनो? पुष्पं तव वेणिकायां गुम्फामि। एवं वा? गुम्फतु। वारे वा मम। अयि, अनन्तरं गृहीतव्यमेतत्, अन्यथा तर्जनम्। रे दिगो, कुत्र गच्छसि? अहं तडागं गच्छामि मत्स्यग्रहणार्थं। कस्मात् गच्छसि रे? तुभ्यं न रोचते नु तत्? तातेन कथितं किम्? अहं वदामि तातं, यदा ते प्रत्यागमिष्यति। न, तातेन न कथितम्। अहमेव गच्छामि। चाचा भवेत् किल तत्र? साधु तर्हि समये प्रत्यागच्छ। आम्। तव किम्? अहं त्वाम् अधुना उपस्थाप्य निद्रापयामि। केवलम् उपस्थाप्य? मया
कदापि गीतं विना निद्रापितं किम्? अस्तु तर्हि वद किं गायामि अधुना? तद् गेयं गीत लिंबोणीच्या झाडामागे चंद्र विरमम्ब अहं गायामि। लिंबोणीच्या झाडामागे चंद्र झोपला ग बाई, आज माझ्या पारस्याला झोप का ग येत नाही। लिंबोणीच्या झाडामागे चंद्र किं जातं दिगो? न तथा। अरे मा खिद्यस्व, अहं ददामि तुभ्यं मत्स्यान्। न चाचा, त्वं शक्नोषि मत्स्यान् ग्रहीतुं, कस्मात् न अहम्? तुभ्यं न रोचते नु मत्स्यग्रहणं, तस्मात् खलु। नाम नाम कस्मिन्नपि कर्मणि कौशल्यं प्राप्तव्यं चेत् तस्मिन् कर्मणि रुचिः आवश्यकी, मनसि श्रद्धा आवश्यकी। एतेन तडागेन तव परिचयः आवश्यकः। प्रतिकोणं तस्य ज्ञानमपि। आम्, तदा एव कौशल्यं प्राप्नोषि। एवं कृते अन्तिमतः स अस्ति एव सर्वं दातुं किम्? आम् दिगो, गृहाण एतत्। मास्तु मास्तु चाचा। अरे गृहाण रे, रिक्तहस्तं न गन्तव्यं त्वया। इदानीं वद, कथमस्ति ते अम्बा? न तादृशी कुशला, परं स्वस्था अस्ति। एवं किल? अस्तु अस्तु, चल साधये अधुना। चल चल। मातृके किं जातं दिगो? दिगो तां परिचारिका आह्वय सत्वरम्। आम्। कमले किं जातं? जलं पिब तावत्। मनो त्वमपि गच्छ, परिचारिका गन्तव्यम्। मनो परिचारिका अभिसत्वरम्। अम्बा, किमर्थमेतावनायासः? एतस्य रोगस्य उपशमनम्
मन अशक्यप्रायम् को वदति एतत् अलं मिथ्या जल्पनेन कासपीडा वर्तते नु तव शस्त्रक्रियार्थं भूरि धनम् आवश्यकम् कुतः स्यात् तस्य व्यवस्था मत्कृते एतावान् व्ययः भवत्वं न शब्दमपि उच्चारेण कासपीडा वर्तते नु तव कुत्र गता एते सर्वे अहं तु वैफल्यग्रस्ता एतेन व्याधिना मरणम् एव युक्तम् अधुना अपि तूष्णीं भवसि वा मा वदनु एव तव किमपि अयुक्तं जातं चेत् अस्माकं कीदृशी अवस्था स्यात् अपि चिन्तितं त्वया दिगुः मनुः तव भर्ता कथं भवेत् तेषां त्वं तु स्वस्था भविष्यसि इति तु सर्वेषाम् आशा न केवलम् आशा परं दृढविश्वासः तवापि तादृशो विश्वासः स्यादेव स भगवान् एव शरण्यः पश्यतु गजरे किं जातम् तातः कदा आगमिष्यति नगरतः न जानामि परम् आगच्छत् सत्वरम् आर्ये शस्त्रक्रिया शीघ्रातिशीघ्रं भवितव्या एव मया औषधं दत्तं पुनरागच्छामि परीक्षणार्थम् आगच्छत् कृपया आम् दिगो दिगो मारोदी शान्तं भव स्वस्था भवेत् सा रेवत्सौ अलं रोदनेन अम्ब सुप्तानु खलु न शब्दं कुरुता स्वस्था भवेत् सा मातृके अपि सत्यं देव वर्तते वा अपि च साधुजनेभ्यः साहाय्यं वितरितं वा अथ किम् इति स सर्वेषां कल्याणं करोति तर्हि कस्मात् न स अस्माकम् अम्बां शीघ्रं स्वस्थां करोति स देव एव समर्थः अशक्यप्रायमपि शक्यं कर्तुम् अपि सत्यम् अथ किं निश्चयेन सर्वं कुशलं भवेत् अद्य मत्स्य न ग्रहणीयः किम्? अद्य प्रभृति एष तडागः तवाधिने एव मम तु अन्तिमदिनः अत्र। अन्तिमदिनः नाम किम्? मम पुत्रः शकीलः स महानगरे वसति स्म। तस्य पत्रमागतं
इदानीं सपर्याप्तं सेवावेतनम् अर्जति। अतः तेन अहं तत्रैव आहूतः। तेन सार्धं निवसतु। पश्य, स लिखति, अब्बू, अधुना न आवश्यकं भवतः सेवाजनम्। भवान् अत्रैव आगच्छतु शाश्वतकालम्। एवं किल? अथ किं, पश्य पत्रम्। गो, अहं साधयामि अधुना। चल, त्वां दर्शयामि मत्स्यग्रहणस्य मम युक्तिम्। चल चल। आवां मिलितः कुर्वः। वदामि, परं कस्मापि मा कथय किमपि। न वदामि। अपि सत्यतया न वदसि? न वदामि, सत्यं। त्वं कथय किम्? अहं देवं प्रति पत्रं प्रेषयामि। किं पत्रं देवं प्रति? किं पत्रं देवं प्रति? आम्, अम्बा शीघ्रं स्वस्था भवेत् इत्यर्थम्। अहं कथयामि देवाय यत् अम्बायाः शस्त्रक्रिया आवश्यकी, अपि च तातस्य समीपे एतावत् धनं नास्ति येन शस्त्रक्रिया साध्य भवेत्। अतः त्वमेव अत्र आगच्छ। कामपि युक्तिं कृत्वा अम्बां रुग्णवाहिकाया नेतुं साहाय्यं कुरु शस्त्रक्रियार्थम्। परं रुग्णवाहिकायाः तथा देवस्य कः सम्बन्धः? अयि, देवेन रुग्णवाहिका प्रेषिता, नाम देवेन धनस्य व्यवस्था कृता। तेन अम्बाया रुग्णालयगमनं तथा शस्त्रक्रिया द्वयमपि साध्य भवेत् खलु? एवमेव।
अवगतम्। परम् अग्रज, किं देवः शृणुयात् एतत् सर्वम्? स शृणोति। मातृका चाचा सा पितृव्या। सत्यं वदसि। त्वं लिखं पत्रम्। सुवाच्य अक्षरैः लिख। देवेन पठितुं शक्यं स्यात्। मनो तूष्णीं तिष्ठ। अग्रज, अपि त्वं जानासि देवस्य गृहसङ्केतः? न जानामि। परं श्वः पितामही पृच्छाव, सा जानीयात्। आम्। चल इदानीं स्वभावः। चल। मातृके अपि निद्रासि? किं जातं मनो? मातृके, देवः कुत्र वसति? किं? देवः कुत्र वसति? देवस्तु सर्वत्र विद्यते। नदेषु, वृक्षेषु, पर्णलतासु, अम्बयाङ्के, तस्या दृढालिङ्गने देवः सर्वत्र अस्ति। अपि ज्ञातं? स्वपरिदानि। ज्ञातम्। किं प्रचलति तव मस्तिष्के? अग्रज, न किमपि। अस्तु तर्हि निद्राहि। आम्। दृढालिङ्गने। अग्रज, किं वा त्वया देवस्य गृहसङ्केतः लिखितः? न प्राप्तः, अतो न लिखितः। परं देवः ध्रुवं प्राप्नुयात् तत्पत्रम्। देवस्य कृते एतत् चम्पकपुष्पम्। किं करोषि? इदानीं पुष्पं किमर्थम्? अरे, देवः प्रसन्नः स्यादित्यर्थम्। अपि च अस्माकं गृहसङ्केतं लिखितं किम्? अन्यथा देवः न जानीयात् किमर्थम् आगन्तव्यमिति। आम्। साधु साधु। देवा काळजी रे माझ्या देवा काळजी रे, देवा काळजी रे माझ्या देवा काळजी रे.
घडते रोजची नवी निराशा सपन गाठीला धरत वेठीला कशी सुटावी आशा फाटक्या झोपेत येऊन पडते रोजची नवी निराशा सपन गाठीला धरत वेठीला कशी सुटावी आशा अवसेची नशिबाला फुलवेची होईल पूर्ण नशिबाला खचून जाऊ नको येईल मुठीत तुझ्याही आभाळ माघार घेऊ नको उगाच वादळ वाऱ्याच्या पाऊल रोखू नको चावी झाली दिसू उद्याचा नव्याने निसर्ग झाली काळची रे देवा काळजी रे माझ्या देवा काळजी रे देवा काळजी रे माझ्या देवा काळजी रे तांबे कस्मात् एवं विलम्बः इदानीं सज्जीभवतु शिरोडकर महोदयाय रोषाय आगतो भवान् इतोपि विलम्बः करणीयः स्यात् किं ताम्बे महाभाग कतिवारं कथितं समये एव करोतु सर्वं कार्यभारमिति आदौ एव डाकविभागः कलङ्कितः जानाति नु भवान् किं सभायाम् आख्यानं कथयामि किं सम्प्रति आरभ्यतां कार्यम् अपावृणोतु तं पत्रकोटलम् अत्र मम पीठके अस्तु तावत् शिरोडकर महोदय मा कुप्यतु अरे एतानि चम्पकदलानि कुत आगतानि ताम्बे महाभाग कस्मादपि पत्रवेषणानि पतितानि किम् अरे अस्मिन् पत्रे तु गृहे सङ्केतानि नास्ति कस्यचित् बालस्य हस्ताक्षरं प्रतिभाति बालस्य किं तर्हि अन्तर्भागे लिखितः स्यात् गृहसङ्केतः किं जातं महोदय जलं महोदय किं जातम् न जानामि अत्र भवत्या पठितं तत्पत्रं पठिते सति एवं गद्गदा जाता एवं महोदय पठतु एतत् शिरोडकर महोदय आलमरुदनेन अवधार्यता ध्रुवं कोऽपि उपायः स्यात् अहं मन्ये वयं सर्वे मिलित्वा साहाय्यं कुर्मः एतस्मिन् विषये किं चिन्तयेत् सत्यं मनुष्यैव मनुष्याला साहाय्यं करोतु सा एव खलु ईश्वरसेवा आम् सत्यम् मनो
त्वं तत्रैव तिष्ठ रुग्णवाहिका आयति वा तत् पश्य आयति चेत् कथय मह्यम् अरे वा लब्धा मया मत्सा चाचा सत्यम आयाती आयाती रे आयाती रुग्णवाहिका आयाती आयाती रे आयाती रुग्णवाहिका आयाती सांग पुढे तुला गड्या भीती कशाची परवावी मुलाची अहो एताभ्यां बालाभ्यां देवाय पत्रं लिखितम् रे बालो नास्तु भयम् ऐ देवेन उत्तरं प्रेषितम् परं पितामही वदति नु देवः सर्वत्र वर्तते इति सत्यं देवः सर्वत्र वर्तते नाम देवेनैव प्रेषिता वयम् अत एव आगता वयम् अत्र नाम कथमेतत् गुणवन्तो खलु बालो एतादृशी बालकं रुग्णवाहिका आयाति धन्यवादः युष्माकं भूरि साहाय्यं जातं चलतु इदानीं शस्त्रक्रियार्थं रुग्णवाहिका आयाति नारळाच्या झाडासारखा मोठा हो आकाशाला हात पण पाय मात्र जमिनीला